ನಮಸ್ಕಾರ ಭಕ್ತರೇ. ಆಂಜನೇಯ ದೇವರಿಗೆ ಕೇಸರಿ ನಂದನ, ಹನುಮಂತ, ವಾಯುಪುತ್ರ, ಪವಮಾನ ಮುಂತಾದ ಹೆಸರುಗಳಿವೆ. ಪವಮಾನ ಅಂದರೆ ಶುದ್ಧಗೊಳಿಸುವಂತಹದ್ದು ಎಂದು. ಇಂದು ನಾವು ಪವಮಾನ ಸೂಕ್ತಂ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ 2 ಸಾಲಿನ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಈ ಮಂತ್ರದಲ್ಲಿ ಹನುಮಂತ ದೇವರಿಗೆ ಹಿರಣ್ಯವರ್ಣವಿದೆ ಎಂದು ಹೇಳಿದ್ದಾರೆ. ಹಿರಣ್ಯವರ್ಣ ಎಂದರೆ ಚಿನ್ನದ ಬಣ್ಣ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಸರ್ವಕಷ್ಟ ಹಾಗೂ ದುಃಖ ನಿವಾರಣೆಯಾಗುತ್ತದೆ. ಕೈ ಹಿಡಿದ ಕೆಲಸದಲ್ಲಿ ಯಶಸ್ಸು ಸಿಗುತ್ತದೆ, ಅಭಿವೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಹಣದ ಕೊರತೆ ನೀಗುತ್ತದೆ. ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ. ಯಾವಾಗ ಕೂಡಲೇ ಶಾಂತಿ ದೊರೆಯುತ್ತದೆ ಎಂದು ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಹೇಳುತ್ತಿದ್ದಾರೆ. ಶ್ಲೋಕವು ಹೀಗಿದೆ: ಶ್ರೇಯೋ ಹಿ ಜ್ಞಾನಮಭ್ಯಾಸಾತ್ ಜ್ಞಾನಾತ್ ಧ್ಯಾನಂ ವಿಶಿಷ್ಯತೆ, ಧ್ಯಾನಾತ್ ಕರ್ಮಫಲ ತ್ಯಾಗಾತ್ ಚಿಂತಿರನಂತರಂ. ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ: ಅಭ್ಯಾಸಕ್ಕಿಂತ ಜ್ಞಾನವು ಹೆಚ್ಚಿನದು, ಜ್ಞಾನಕ್ಕಿಂತ ಧ್ಯಾನವು ವಿಶೇಷವಾದದ್ದು, ಧ್ಯಾನಕ್ಕಿಂತ ಕರ್ಮಫಲ ತ್ಯಾಗವು ಶ್ರೇಷ್ಠವು. ಈ ತ್ಯಾಗದಿಂದ ಕೂಡಲೇ ಶಾಂತಿಯು ದೊರೆಯುತ್ತದೆ ಎಂದು. ಭಕ್ತರೇ, ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ನನ್ನದೊಂದು ವಿನಂತಿ. ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ. ಮಂತ್ರ ಕೇಳುವಾಗ ಜಯ ಆಂಜನೇಯ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಹಾಗೂ ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಭಕ್ತರೇ, ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿ. ಓಂ ಹಿರಣ್ಯವರ್ಣಾಃ ಶುಚಯಃ ಪಾವಕಾಯ ಸುಜಾತಃ ಕಶ್ಯಪೋ ಯಾಸ್ವಿಂದ್ರಃ. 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 ಓಂ ಹಿರಣ್ಯವರ್ಣಾಃ ಶುಚಯಃ ಪಾವಕಾಯ ಸುಜಾತಃ ಕಶ್ಯಪೋ ಯಾಸ್ವಿಂದ್ರಃ.
ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः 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 ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः
ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः
ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः ॐ हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः